नमस्कारः। अस्याम् EPG पाठशालायां भवतीनां च हार्दं स्वागतं करोमि। अहम् अस्मि अशोक थपलियालः। श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे वास्तुशास्त्रविभागे कार्यरतोऽस्मि। अस्मिन् पाठे भवन्तः नाभसयोग विषये पठिष्यन्ति। नवः विषयाः ये योगाः सन्ति ते नाभसयोगाः। नाभसयोगाः राजयोगान्तर्गतं समागच्छन्ति। तत्र राजयोगाः विविधाः सन्ति। राजयोगाः, महाराजयोगाः प्रभृतयः। तेषु नाभसयोगः अन्यतमः। नाभसयोगः प्रायः ग्रहाणां राशीनां भावानां संस्थित्यनुसारेण भवन्ति। अद्य वयम् अस्मिन् पाठे नाभसयोगानां विषये विस्तरेण पठिष्यामः। तत्र राजयोगाः सन्ति यथा वर्गोत्तम गते लग्ने चन्द्रे वा चन्द्रवर्जिते चतुराद्ये गृहे दृष्टे नृपाद्वाविंशतिः स्मृतः। एतेषु अन्तर्गतमेव ये नाभसयोगाः सन्ति तत्र नाभसयोगाः द्वात्रिंशत् सन्ति। तेषु द्वौ दलयोगौ, त्रयः आश्रययोगः, 20 आकृतियोगः, 7 च संख्यायोगाः सन्ति। एतेषु विषयेषु अद्य वयम् अत्र विस्तरेण पठिष्यामः। तत्र नाभसयोगाः के सन्ति इति विषये कथितमस्ति। यूपेषु शक्ति यवदण्ड गदा समुद्र क्षत्रार्ध चन्द्र सकटाम्बुज पक्ष योगाः नवचक्र वज्र हलकारमुख कूटवापी श्रृंगाटकास्य विविधाकृति 20 स्युः। रज्जुर्नलस्य मुशला स्त्रितयाश्रयाख्याः श्रग्भोगिनौ तो दलयोग भवो भवेताम् वीणादयास्य कर्तिता वरदाम पाश केदारशूलयुग गोलक 7 संख्या। तत्र पूर्वमेव भणितमस्ति यत् नाभसयोगेषु 3 आश्रययोगाः। ते सन्ति रज्जुः, नलः, मुशलश्च। तत्र 2 दलयोगौ, शग, सर्पश्च। एवमेव आकृतियोगाः सन्ति 20। ते सन्ति यूपः, इषुः, शक्तिः, यवः, दण्डं, गदा, समुद्रः, क्षत्रम्, अर्धचन्द्रं, शकटम्, अम्बुजं, पक्षियोगः, नवः, चक्रं, वज्रं, हलं, कार्मुकं, कूटं, वापी, श्रृंगाटकः। एवमेव संख्यायोगाः 7 सन्ति। ते क्रमशः वीणा, दामः, पाशः, केदारः, शूलं, युगं, गोलकं च। अधुना वयम् आश्रययोगानां विषये तेषां शुभाशुभफलविषये च पठिष्यामः। सर्वप्रथमम् अस्ति रज्जुयोगः। जन्मकाले यदा सर्वे ग्रहाः चरराशौ स्थिताः भवन्ति तदा रज्जुयोगः भवति। अस्य तात्पर्यम् अस्ति यत् रज्जुयोगः तदा भवति यदा एकस्मिन् चरराशौ अथवा द्वयोः चरराशयोः अथवा 3 चरराशिषु अथवा 4 चरराशिषु सर्वे ग्रहाः सूर्यादयः भवन्ति। अस्मिन् योगे समुत्पन्नः जातकः परदेशे सततम् अटनशीलः भवति, ईर्ष्यालुः भवति। एवमेव लघुजातकं कथितम् अस्ति। अस्मिन् योगे समुत्पन्नः जातकः विदेशेषु अटनशीलः, ईर्ष्यालुश्च भवति। द्वितीयो योगः अस्ति मुशलयोगः। तत्र जन्मकाले यदि सर्वे ग्रहाः स्थिरराशिषु अर्थात् वृष, सिंह, कुंभ, वृश्चिक राशिषु स्थिताः भवन्ति तदा मुशलयोगः भवति। मुशलयोगे समुत्पन्नः जातकः मानी, धनवान, बहुषु कार्येषु शक्तः,
बहुकर्मारंभशीलश्च भवति। तृतीयः आश्रययोगः अस्ति नलयोगः। यदा सूर्यादि सर्वे ग्रहाः द्विषभाव राशौ अर्थात मिथुन, कन्या, धनु, वृष राशिषु स्थिताः भवन्ति तदा नलयोगः भवति। अत्र ध्यातव्यम् अस्ति अस्मिन् योगे चर राशिषु स्थिर राशिषु कोऽपि ग्रहः न स्यात्। केवलं द्विषभाव राशिषु एव सर्वे ग्रहाः भवेयुः, तदा एव नलयोगः घटते। अस्मिन् योगे समुत्पन्नः जातकः धनवान् परन्तु अंगहीनः दृढ़निश्चययुक्तः निपुणश्च भवति। यथा उक्तं लघुजातके आचार्य वराहमिहिरेण चर भवनादिषु सर्वैः आश्रयजा रज्जुमुसलनलयोगाः ईर्ष्युमानी धनवान क्रमेण कुलविश्रुतः सर्वे। अर्थात चर भवनादि स्थितेषु सूर्यादि ग्रहेषु क्रमशः रज्जुयोगः, मुशलयोगः, नलयोगश्च भवति। एतेषु सर्वेषु योगेषु समुत्पन्नः जातकः ईर्ष्याशीलः भवति, परन्तु स धनवान् भवति, अपि च कुलविश्रुतोऽपि भवति। अग्रे दलयोग विषये वयं पठामः। पूर्वमेव कथितम् अस्ति यत् दलयोगौ द्वौ। प्रथमः अस्ति श्रकयोगः अर्थात मालायोगः, द्वितीयः अस्ति सर्पयोगः। तत्र केन्द्रभावेषु यदि सौम्यग्रहाः भवेयुः तदा भवति मालायोगः, परन्तु अत्र ध्यातव्यं यत् केन्द्रातिरिक्त भावेषु कोऽपि ग्रहः न स्यात्। केवलं केन्द्रे एव सर्वे ग्रहाः स्युः, तदा एव मालायोगः संघटते। द्वितीयः योगः अस्ति सर्पयोगः। तत्र प्रथमयोगः अस्ति श्रकयोगः अर्थात मालायोगः। तत्र केन्द्रभावेषु सौम्यग्रहाः स्थिताः भवन्ति। तत्र केन्द्रभावेषु यदि कश्चित् अपि पापग्रहः न स्यात्, केन्द्रातिरिक्त भावेषु पापग्रहाः स्युः, तदा मालायोगः संघटते। द्वितीयः योगः अस्ति सर्पयोगः। यदि जन्मकुण्डल्यां पापग्रहाः सूर्यः, भौमः, शनिः, पापयुक्त बुधः, क्षीणचन्द्रः एते पापग्रहाः। यदि एते पापग्रहाः केन्द्रभावेषु स्थिताः भवन्ति, केन्द्रे कश्चित् अपि शुभग्रहः न स्यात्, तदा एव घटते सर्पयोगः। एतौ द्वौ दलयोगौ लघुजातके आचार्य वराहमिहिरेण एतयोः योगयोः चन्द्रः न स्वीकृतः, परञ्च अन्येषु सर्वेष्वपि जातकग्रन्थेषु च चन्द्रः शुक्लकृष्णपक्षभेदेन क्षीणत्वं शुभाशुभरूपेण स्वीकृतः अस्ति। तत्र सर्पयोगे समुत्पन्नः जातकः दुःखितः भवति, तथा च मालायोगे समुत्पन्नः जातकः सुखभोक्ता भवति। यथोक्तं लघुजातके आचार्य वराहमिहिरेण केन्द्रत्रयैः पापैः शुभैर्दलाख्या बहिश्च माला सर्वेति दुःखितानां मालायां जन्म सुखिनां च। अग्रे वयम् आकृति योगानां विषये पठिष्यामः। तत्र आकृति योगः 20 संख्यकाः सन्ति। तेषु क्रमशः वयं गदा, शकट, विहग, श्रृंगाटक, हलयोगानां लक्षणं तत्फलं च सर्वप्रथमं पठिष्यामः। सर्वप्रथमम् अस्ति गदायोगः। जन्मकाले यदा द्वयोः केन्द्रयोः सर्वे ग्रहाः स्थिताः भवन्ति तदा गदाख्यो योगः भवति। पुनः गदायोगोऽपि चतुर्विधो भवति। लग्नचतुर्थस्थैः एकः, चतुर्थसप्तमस्थैः द्वितीयः, सप्तमदशमस्थैः
तृतीयः, दशम लग्नस्थ ही चतुर्थः। अपरयोगः अस्ति शकटयोगः। जन्मकाले यदि सर्वे ग्रहाः लग्ने सप्तमे च स्थिताः भवन्ति तदा शकटयोगः समुत्पद्यते। अपरयोगः अस्ति विहंगयोगः। विहंग नाम पक्षी, अतः पक्षियोगो वा। जन्मकाले यदि दशम चतुर्थयोः भावयोः सर्वे ग्रहाः स्थिताः स्युः तदा भवति विहंगयोगः। शृंगाटकयोगः। जन्मकाले यदि त्रिकोण स्थानेषु अर्थात लग्न, पंचम, नवम भावेषु सर्वे ग्रहाः स्थिताः भवन्ति तदा भवति शृंगाटकयोगः। एतेषां योगानां विषये लघुजातके कथितम् अस्ति। द्विरन्तरकेन्द्रस्थे हि गदा विलग्नास्तस्थितिः शकटाख्यः शकटं खचतुर्थयोर्विहंगः शृंगाटकमुदय सुतनवगैः। अर्थात समीपवर्ती द्वयोः केंद्र स्थानयोः यदि सर्वे ग्रहाः स्युः तदा गदायोगः। लग्ने सप्तमे च यदि सर्वे ग्रहाः स्युः तदा शकटाख्या योगः। एवमेव चतुर्थ भावे दशम भावे च यदि सर्वे ग्रहाः स्थिताः स्युः तदा विहंग योगः। अपि च यदि लग्ने पंचमे नवमे च यदि सर्वे ग्रहाः स्थिताः स्युः तदा शृंगाटक योगो भवति। अग्रे वयं हलयोग विषये पठिष्यामः। जन्मकुंडल्यां लग्नं विवर्ज्य यदा अन्यत्र स्थानत्रये सर्वे ग्रहाः परस्परं त्रिकोणगताः संस्थिताः स्युः तदा हलाख्यो योगो भवति। स च त्रिविधः। द्वितीय षष्ठ दशमस्तैरेकः, तृतीय सप्तम लाभगैः द्वितीयः, चतुर्थ अष्टम द्वादशगैः तृतीयः। एतेषु सर्वे ग्रहे गते सति हलयोगः स्यात्। गदायोगे यस्य जातकस्य जन्म भवति स जातकः यज्ञयागादिकर्मेषु निरतः अर्थार्जनशीलस्य भवति। शकटयोगे समुत्पन्नः जातकः शकटवृत्तिं करोति। विहंगयोगे समुत्पन्नः जातकः दूतः परिभ्रमणशीलः कलहशीलश्च भवति। शृंगाटकयोगे समुत्पन्नः जातकः चिरसुखी हलाख्ये च समुत्पन्नः जातकः कृषिकर्मणि सर्वदा निरतो भवति। यथोक्तं बृहज्जातके यज्वार्थभाक सततम् अर्थरुचिर्गदायां तद्वृत्तिभुक् शकटजः सरोजः कुदारः दूतोटनः कलहकृत् विहगे प्रदृष्टः शृंगाटके चिरसुखी कृषिकृत हलाख्ये। अर्थात गदा योगी समुत्पन्नः जातकः यज्ञ यागादि कर्म निरतः सर्वदा एव भवति। तस्य अर्थार्जने रुचिः भवति। शकट नाम योगे समुत्पन्नः जातकः शकट वृत्तिं प्राप्नोति। अपि च स रोगवान् कुदारः अर्थात कुरूपा अथवा कुत्सित वृत्तियुक्ता दारेण युक्तो भवति। यस्तु विहंग योगे समुत्पन्नो भवति स जातकः दूतः निरंतर भ्रमणशीलः कलहयुक्तश्च भवति। अर्थात नित्यं कलहं करोति। शृंगाटक योगे समुत्पन्नः जातकः चिरसुखी भवति। अर्थात स निरंतरं सुखं अवाप्नोति। यह जातकः हल नाम योगे समुत्पन्नो भवति स जातकः कृषिकर्मणा सुवृत्तिं प्राप्नोति। अधुना वयं वज्र यव कमल वापी योगानां विषये पठिष्यामः। वज्रयोगः यस्य जन्मकाले लग्न सप्तमयोः सर्वे शुभग्रहाः स्थिताः स्युः अपि च चतुर्थदशम भावयोः सर्वे पापग्रहाः स्थिताः स्युः तदा वज्रयोगः संभवति। परंतु जन्मकुंडल्याम् अयं योगः न घटते। यतोहि सूर्यः पापग्रहः, बुध शुक्रौ शुभग्रहौ,
सूर्यात् चतुर्थ भवने बुध शुक्रौ कदापि न भवेताम्, परंतु अस्मिन् योगे पापग्रहतः सौम्यग्रहा चतुर्थ भावे समापतन्ति। अतः जन्मकुण्डल्यं तु न, परंतु नवमांशादि कुंडल्यां योगोऽयं संघटते। मतांतरेण यदि लग्ने सप्तमे शुभग्रहाः स्युः अथवा चतुर्थ दशम भावेषु पापग्रहाः स्युः तदा वज्रयोगः भवति इति अस्ति। योगोऽयं विचारणीयः अस्ति। यवयोगः यदि लग्न सप्तमे सर्वे पापग्रहाः स्युः चतुर्थ दशम भावयोः सर्वे शुभग्रहाः स्थिताः स्युः तदा यवयोगः भवति। परंतु अत्रापि वज्रयोगवत् सूर्यात् बुध शुक्रौ चतुर्थ भावे भवतः यत्तु जन्मकुण्डल्यां न संभवति। अस्मिन् विषये आचार्य वराहमिहिरेण कथितम् अस्ति, पूर्वशास्त्रानुसारेण मया वज्रादयः कृतः चतुर्थे भवने सूर्यात् जशितो भवता कथम्। अर्थात पूर्वशास्त्रानुसारेण यथा पाराशरादिभिः कथितः अस्ति तदनुसारेण मया वज्रादयः योगः कथितः, परंतु सूर्यात् बुध शुक्रौ चतुर्थ भावे कथं भवेताम् इति विप्रतिपत्तिः अस्ति। वस्तुतः यदि अत्र विकल्पस्य प्रयोगः क्रियते तदा योगोऽयं संघटते। अथवा नवांशादि कुंडलीषु एतौ योगौ संघटेते। अस्तु, अग्रे वयं पठामः कमलयोग विषये। सौम्यग्रह अर्थात शुभग्रह पापग्रह वा सर्वे चतुर्षु एव केंद्र भावेषु संस्थिताः स्युः। अर्थात पापग्रहो भवेत् शुभग्रहो भवेत्। सर्वे एव ग्रहाः यदि केंद्र स्थाने संस्थिताः भवन्ति तदा भवति कमलयोगः। तदनन्तरम् अस्ति वापी योगः। केंद्रातिरिक्त स्थानेषु यदि शुभग्रह पापग्रह सर्वे संस्थिताः स्युः तदा वापी योगः भवति। कथयितुं शक्यते, पणफर आपोक्लिब स्थानेषु सर्वे ग्रहाः स्युः तदा एव वापी योगौ भवति। यथोक्तम् आचार्य वराहमिहिरेण लघुजातके क्रूरैः सुखकरमस्थैः सौम्यैः हृदयास्त संस्थितिर्वज्रं यव इति तद विपरीतैः मिश्रैः कमलं च्युतैर्वापि। अर्थात क्रूर ग्रह भौम सूर्य शनैः एते चतुर्थ भावे दशम भावे वा संस्थिताः स्युः। उदये अर्थात लग्ने, अस्ति अर्थात सप्तम भावे, सौम्ये अर्थात शुभग्रह चंद्र बुध गुरु शुक्राः एते संस्थिताः स्युः तदा भवति वज्र योगः। एतद् विपरीतम् अस्ति यवयोगः। अर्थात लग्ने सप्तमे सर्वे पापग्रहाः स्थिताः स्युः चतुर्थे दशमे च सर्वे शुभग्रहाः स्थिताः स्युः तदा भवति यवयोगः। यदि केंद्रस्थानेषु सर्वे ग्रहाः विविस्त्रः पापः शुभः सर्वे वाः स्थिताः स्युः तदा भवति कमलयोगः। च्युतैः अर्थात केंद्रातिरिक्त भावेषु यदि सर्वे ग्रहाः स्थिताः स्युः तदा भवति वापी योगः। अग्रे वयं यूप शर शक्ति दंड योगानां विषये पठिष्यामः। प्रथमं यूप योगः। यस्य जातकस्य जन्मनि क्रमशः लग्नात् चतुर्थ भावं यावत् सर्वे ग्रहाः संस्थिताः स्युः तदा भवति यूप योगः। अर्थात लग्ने द्वितीये तृतीये चतुर्थ भावे च सर्वे ग्रहाः संस्थिताः स्युः तदा यूप योगः भवति। अग्रे अस्ति शर योगः। एवमेव लग्नात् सप्तम भाव पर्यन्तं यदि सर्वे ग्रहाः संस्थिताः स्युः तदा भवति शर योगः। अर्थात चतुर्थ पंचम षष्ठ सप्तम भावेषु
यदि सर्वे ग्रहाः स्थिताः स्युः तदा भवति शरयोगः। अग्रे अस्ति शक्तियोगः। एवमेव क्रमेण सप्तम भावात् दशम भाव पर्यन्तं यदि सर्वे ग्रहाः स्थिताः स्युः तदा भवति शक्तियोगः। अर्थात सप्तमे अष्टमे नवमे दशम भावेषु सूर्यादयः सर्वे ग्रहाः स्थिताः स्युः तदा शक्तियोगो भवति। दण्डयोगः। दशम भावात् लग्न पर्यन्तं यदि सर्वे ग्रहाः स्थिताः स्युः तदा भवति दण्डयोगः। अर्थात दशमे एकादशे द्वादशे लग्ने च यदि सर्वे ग्रहाः सूर्यादयः स्थिताः भवन्ति तदा दण्डयोगः भवति। यथोक्तम् आचार्य वराहमिहिरेणापि बृहज्जातके कंटकादि प्रवृत्तेस्तु चतुर्ग्रह गतिर्ग्रहैः यूपेषु शक्तिदण्डाख्यः होराद्यैः कंटकैः क्रमात्। अर्थात होराद्यैः लग्नारंभतः कंटकादि प्रवृत्तेस्तु चतुर्ग्रह गतिर्ग्रहे अर्थात लग्नात् चतुर्थ भाव पर्यंतम, चतुर्थ भावात् सप्तम भाव पर्यंतम, सप्तम भावात् दशम भाव पर्यंतम, दशम भावात् लग्न भाव पर्यंतम यदि सर्वे ग्रहाः क्रमशः स्थिताः स्युः तदा क्रमशः भवन्ति यूप इषु अर्थात शरनाम योगः, शक्ति योगः, दंड योगश्च। लघु जातकेपि यूपादि चतुर्णाम योगानां विषये कथितम् अस्ति। लग्नादिकण्डकेभ्यश्च चतुर्ग्रहावस्थितेर्ग्रहेर्योगाः यूपेषु शक्तिदण्डा वज्रादीनां फलान्यस्मात्। अधुना वयं पूर्वोक्तानां वज्रादियोगानां किं फलं भवति, जातकस्य कृते एते योगाः किं किं फलं प्रयच्छन्ति अस्मिन् विषये पठिष्यामः। तत्र बृहज्जातके कथितम् अस्ति वज्रेन्त्यपूर्वसुखिनः सुभगोतिशूरः शौर्यान्वितोऽप्यथ यवे सुखितो वयोन्तः विख्यातकीर्त्यमित सौख्यगुणस्य पद्मे वाप्यां तनुस्थिरसुखो निधिकृन्नदाता। अर्थात जातकस्य बाल्यावस्था वृद्धावस्था तो सुखपूर्वकं व्यतीतं भवति, परन्तु तस्य यौवनावस्था दुःखपूर्णा भवति। अपि च वज्रयोगे समुत्पन्नः जातकः संग्रामधीरो भवति। यवाख्ये योगे समुत्पन्नः जातकः पराक्रमयुक्तः, बाल्ये वार्धक्ये च दुःखयुक्तः, परन्तु यौवने युवावस्थायां सुखी भवति। कमलयोगे समुत्पन्नः जातकः धनयुक्तः, विद्यायुक्तः, शौर्ययुक्तः, अपि च गुणान्वितो भवति। कमलयोगोत्पन्न जातकः विख्यात कीर्तियुक्तश्चापि भवति। वापि योगे यः जातकः उत्पन्नो भवति स स्वल्प सुखयुक्तः अपि च कृपणो भवति। अग्रे यूप नाम योगे जातकः त्यागी भवति, दाता भवति, यज्ञादि श्रेष्ठ कर्मणि निरतो भवति। शर नाम योगे समुत्पन्नः जातकः बन्धनपालः, शर निर्माता, वधरुचि युक्तश्च भवति, अर्थात वधिको भवति। यस्य जन्मनि शक्ति योगो भवति स जातकः नीचकार्याणां कर्ता, अलसयुक्तः, सुखेर्विमुक्तः, धनिश्चापि विमुक्तः भवति। कथयितुं शक्यते स निर्धनो भवति। यस्य जन्मकाले दण्डयोगो भवति तादृशः जातकः पुत्रादिभिः विरहितः, दासवृत्तिं शूद्रवृत्तिं च करोति। यथोक्तम् आचार्य वराहमिहिरेण बृहज्जातके त्यागात्मवान् क्रतुवरेर्यजते च यूपे हृंशोऽथ गुप्त्यधिकृतः शरकृच्छराख्ये नीचोलसः सुखधनिर्वियुतश्च शक्तौ दण्डे प्रियर्विरहितः
पुरुषोऽन्त्यवृत्तिः। लघुजातकेऽपि तथा एव कथितम् अस्ति यथा आद्यन्तयोः सुखयुतः सुखभाङ्गमध्ये धनान्वितो अल्पसुखः त्यागी हिंस्रः धनवर्जितः पुमान् पीर्वियुक्तश्च। आकृतियोगेषु एव वयम् अग्रे नवयोग कूटयोग छत्रयोग चापयोग अर्धचंद्र योगानां च विषये तेषां लक्षणं तेषां फलं च तेषां लक्षणविषये तेषां फलविषये च पठिष्यामः। नौकायोगः जन्मलग्नात् प्रथम द्वितीय तृतीय चतुर्थ पंचम षष्ठ सप्तम भावेषु यदि सर्वे ग्रहाः संस्थिताः स्युः तदा भवति नौकायोगः। तदग्रे अस्ति कूटयोगः। जन्मांगे चतुर्थ भावे पंचम भावे षष्ठ भावे सप्तम भावे अष्टम भावे नवम भावे दशम भावे च यदि एतेषु भावेषु सर्वे ग्रहाः संस्थिताः स्युः तदा भवति कूटयोगः छत्रयोगः। जन्मलग्नात् सप्तम अष्टम नवम दशम एकादश द्वादश लग्न भावेषु च यदि सर्वे ग्रहाः संस्थिताः स्युः तदा भवति क्षत्रयोगः चापयोगः। एवमेव जन्मलग्नात् दशम एकादश द्वादश लग्न द्वितीय तृतीय चतुर्थ भावेषु सर्वे ग्रहाः संस्थिताः स्युः तदा भवति चापयोगः। अनन्तरम् अर्धचंद्रयोगः सन्ति। अर्धचंद्रयोगः अष्टविधः भवन्ति। तद्यथा जन्मलग्नात् द्वितीय तृतीय चतुर्थ पंचम षष्ठ सप्तम अष्टम भावेषु यदि सर्वे ग्रहाः संस्थिताः भवन्ति तदा भवति प्रथम अर्धचंद्रयोगः। एवमेव जन्मलग्नात् तृतीय चतुर्थ पंचम षष्ठ सप्तम अष्टम नवम भावेषु सर्वे ग्रहाः संस्थिताः भवन्ति तदा भवति द्वितीय अर्धचंद्रयोगः। पुनः अग्रे पंचम भावतः एकादश भाव पर्यन्तम् अर्थात पंचम षष्ठ सप्तम अष्टम नवम दशम एकादश भावेषु यदि सर्वे ग्रहाः संस्थिताः भवन्ति तदा भवति तृतीयः अर्धचंद्रयोगः। पुनः अग्रे षष्ठ भावे सप्तम भावे अष्टम भावे नवम भावे दशम भावे एकादश भावे द्वादश भावे च यदि सर्वे ग्रहाः स्थिताः भवन्ति तदा भवति चतुर्थः अर्धचंद्रयोगः। पुनः अग्रे अष्टम स्थानतः द्वितीय स्थानपर्यन्तं यदि सर्वे ग्रहाः संस्थिताः भवन्ति अर्थात अष्टम नवम दशम एकादश द्वादश लग्न द्वितीय भावेषु सर्वे ग्रहाः स्युः तदा भवति पंचम अर्धचंद्रयोगः। नवम भावात् तृतीय भाव पर्यन्तम् अर्थात नवम दशम एकादश द्वादश लग्न द्वितीय तृतीय भावेषु यदि सर्वे ग्रहाः संस्थिताः भवन्ति तदा भवति षष्ठः अर्धचंद्रयोगः। एवं क्रमेण एकादश भावतः पंचम भाव पर्यन्तम् अर्थात एकादश द्वादश लग्न द्वितीय तृतीय चतुर्थ पंचम भावेषु यदि सर्वे ग्रहाः संस्थिताः भवन्ति तदा भवति सप्तमः अर्धचंद्रयोगः। अनेन प्रकारेणैव यदि द्वादश भावतः षष्ठ भाव पर्यन्तं सर्वे ग्रहाः संस्थिताः भवन्ति अर्थात द्वादश लग्न द्वितीय तृतीय चतुर्थ पंचम षष्ठ भावेषु यदि सर्वे ग्रहाः संस्थिताः भवन्ति तदा भवति अष्टमः अर्धचंद्रयोगः। यथोक्तम् आचार्य वराहमिहिरेण तद्वत् सप्तमषष्ठेः नौ कूट छत्र कार्मुकाणि स्युः नावाद्यैरप्येवं कंटकान्यस्तैः स्मृतो अर्धशशी। अधुना वयं चक्र समुद्र योगयोर्विषये पठिष्यामः। तत्र चक्रयोगस्य किं लक्षणम् अस्मिन् विषये
आचार्य वराहमिहिरेण कथितम् अस्ति एकान्तरेर्विलग्नात् षड्भवनावस्थिते गृहेश्च चक्रम, अर्थात जन्म लग्नात् आरभ्य एकस्मात् भावात् परम एकम भावम परित्यज्य षड राशिषु सर्वे ग्रहाः यदि सस्ता स्युः तर्हि भवति चक्रयोगः। पुनः समुद्रयोगस्य लक्षणं यथोक्तम् आचार्य वराहमिहिरेण अर्थाच्च तद्वत् उददिनो प्रवृत्ति फलान्यथो क्रमशः, अर्थात अनेनैव प्रकारेण यथा चक्रयोगे कथितमस्ति तद्वत् प्रकारेणैव जन्मलग्नात् तृतीये पंचमे सप्तमे नवमे दशमे लग्ने च यदि एतेषु भावेषु सर्वे ग्रहाः सस्ता स्युः तर्हि भवति समुद्रयोगः। एवञ्च बृहज्जातके अपि कथितम् आचार्य वराहमिहिरेण एकान्तर्गतेरर्थात् समुद्र षड्गृहाश्रिते विलग्नादिस्थिते चक्रम इत्याकृतिः संग्रह। अस्मिन् पाठ्यांशे भवन्तः नावसयोगानां विषये विस्तरेण पठितवन्तः। भवन्तः पठितवन्तः यत् चर स्थिर दुष्भाव राशिषु ग्रहाणां संस्थितिवशात् क्रमशः रज्जु मुशल नल योगा भवन्ति। नावसयोगान्तर्गतमेव द्वौ दलयोगो भवतः, स्रकयोगः सर्पयोगश्च। एवमेव 20 आकृतियोगाः भवन्ति। ते सन्ति यूप इषु शक्ति प्रभृतयः। अन्ते भवन्तः पठितवन्तः यत् 7 संख्यायोगाः भवन्ति, वीणा दाम प्रभृतयः। एते योगाः ग्रहाणाम् उच्चादिषष्टिवशात् न भवन्ति, अपितु ग्रहाणां भावेषु संस्थितिवशात् भवन्ति। मन्ये एतेषां नावसयोगानां लक्षणानि पठित्वा तेषां फलं च ज्ञात्वा भवन्तः अस्मिन् विषये सुपरिचिताः अभवन्। धन्यवादः।